श्री हनुमदष्टोत्तर शतनाम स्तोत्र विनियोगः। ओम अस्य श्री हनुमदष्टोत्तर शतनाम स्तोत्र मंत्रस्य सदाशिव ऋषिः अनुष्टुप् छन्दः। श्री हनुमान देवता राम बीजं ह्रीं शक्तिः रोम कीलकं। श्री हनुमद्देवता प्रसाद सिद्ध्यर्थे जपे विनियोगः। अथ ध्यानम् ध्यायेद् बालदिवाकरद्युतिनिभं देवारिदर्पापः। देवेन्द्रप्रमुखः प्रशस्तयशसं देदीप्यमानं ऋचा। सुग्रीवादिसमस्तवानरयुतं सुव्यक्ततत्त्वप्रियं संरक्तारुणलोचनं पवनजं पीताम्बरालंकृतम्। ओम हनुमान स्थिरकीर्तिश्च तृणीकृतजगत्त्रयः। सुरपूज्यस्सुरश्रेष्ठो सर्वाधीशस्सुखप्रदः। ज्ञानप्रदो ज्ञानगम्यो विज्ञानी विश्ववन्दितः। वज्रदेहो रुद्रमूर्ति दग्धलङ्कावरप्रदः। इन्द्रजिद्भयकर्ता च रावणस्य भयङ्करः। कुम्भकर्णस्य भयदो रमादासः कपीश्वरः। लक्ष्मणानन्दकरो देवः कपिसैन्यस्य रक्षकः। सुग्रीवा सचिवो मन्त्री पर्वतोत्पाटनो प्रभुः। आजन ब्रह्मचारी च गम्भीरध्वनिभीतिदः। सर्वेषोज्वरहारी च ग्रहकूटविनाशकः। ढाकिनी ध्वंसकत्सर्वा भूतप्रेतविदारणः। विषहर्ता च विभवो नित्यः सर्वजगत्प्रभुः। भगवान् कुण्डलीदण्डी स्वर्णयज्ञोपवीतधृत। अग्निगर्भः स्वर्णकान्तिः द्विभुजस्तु कृताञ्जलिः। ब्रह्मास्त्रवारणः शान्तो ब्रह्मण्यो ब्रह्मरूपधृत। शत्रुहन्ता कार्यदक्षो ललाटाक्षो परेश्वरः। लङ्कोद्दीपो महाकायः रणशूरो मितप्रभः। वायुवेगी मनोवेगी गरुडस्य समोजसे। महात्मा विष्णुभक्तश्च भक्ताभीष्टफलप्रदः। सञ्जीविनी समाहर्ता सच्चिदानन्दविग्रहः। त्रिमूर्ति पुण्डरीकाक्षो विश्वजिद्विश्वभावनः। विश्वहर्ता विश्वकर्ता भवदुःखैकभेषजः। वह्नितेजो महाशान्तो चन्द्रस्य सदृशो भवः। सेतुकर्ता कार्यदक्षो भक्तपोषणतत्परः। महायोगी महाधैर्यो महाबलपराक्रमः। अक्षहन्ता राक्षसघ्नो धूम्राक्षवधकृन्मुने। ग्रस्तसूर्यो शास्त्रवेत्ता वायुपुत्रः प्रतापवान्। तपस्वी धर्मनिरतो कालनेमी वधोद्यमः। छायाहर्ता दिव्यदेहो पावनः पुण्यकृत्शिवः। लङ्काभयप्रदो धीरो मुक्ताहारविभूषितः। मुक्तिदो भुक्तिदश्चैव शक्तिदः शङ्करस्तथा। हरिर्निरञ्जनो नित्यो सर्वपुण्यफलप्रदः। इतीदं श्रीहरिः पुण्य नामाष्टोत्तरशतम्। पठनाश्रवणान्मर्त्यः जीवन्मुक्तो भवेद्रिवा। ओम हनुमान स्थिरकीर्तिश्च तृणीकृतजगत्त्रयः। सुरपूज्यस्सुरश्रेष्ठो सर्वाधीशस्सुखप्रदः। ज्ञानप्रदो ज्ञानगम्यो विज्ञानी विश्ववन्दितः। वज्रदेहो रुद्रमूर्ति दग्धलङ्कावरप्रदः। इन्द्रजिद्भयकर्ता च रावणस्य भयङ्करः। कुम्भकर्णस्य भयदो रमादासः कपीश्वरः। लक्ष्मणानन्दकरो देवः कपिसैन्यस्य रक्षकः। सुग्रीवा सचिवो मन्त्री पर्वतोत्पाटनो प्रभुः।
आजन ब्रह्मचारी च गंभीरध्वनिभीतिदः सर्वेषोज्वरहारी च ग्रहकूटविनाशकः ढाकिनी ध्वंसकत्सर्वा भूतप्रेतविदारणः विषहर्ता च विभवो नित्यः सर्वजगत्प्रभुः भगवान् कुण्डलीदण्डी स्वर्णयज्ञोपवीतधृत अग्निगर्भः स्वर्णकान्तिः द्विभुजस्तु कृताञ्जलिः ब्रह्मास्त्रवारणः शान्तो ब्रह्मण्यो ब्रह्मरूपधृत शत्रुहन्ता कार्यदक्षो ललाटाक्षो परेश्वरः लङ्कोद्वीपो महाकायः रणशूरो मितप्रभः वायुवेगी मनोवेगी गरुडस्य समोजसे महात्मा विष्णुभक्तश्च भक्ताभीष्टफलप्रदः संजीविनी समाहर्ता सच्चिदानन्दविग्रहः त्रिमूर्ति पुण्डरीकाक्षो विश्वजिद्विश्वभावनः विश्वहर्ता विश्वकर्ता भवदुःखैकभेषजः वह्नितेजो महाशान्तो चन्द्रस्य सदृशो भवः सेतुकर्ता कार्यदक्षो भक्तपोषणतत्परः महायोगी महाधैर्यो महाबलपराक्रमः अक्षहन्ता राक्षसघ्नो धूम्राक्षवधकृन्मुने ग्रस्तसूर्यो शास्त्रवेत्ता वायुपुत्रः प्रतापवान् तपस्वी धर्मनिरतो कालनेमी वदोद्यमः छायाहर्ता दिव्यदेहो पावनः पुण्यकृत्शिवः लङ्काभयप्रदो धीरो मुक्ताहारविभूषितः मुक्तिदो भुक्तिदश्चैव शक्तिदः शङ्करस्तथा हरिर्निरञ्जनो नित्यो सर्वपुण्यफलप्रदः इतीदं श्रीहरिः पुण्य नामाष्टोत्तरशतम् पठनाश्रवणान्मर्त्यः जीवन्मुक्तो भवेद्रिवा ॐ हनुमान् स्थिरकीर्तिश्च तृणीकृतजगत्त्रयः सुरपूज्यसुरश्रेष्ठो सर्वाधीशः सुखप्रदः ज्ञानप्रदो ज्ञानगम्यो विज्ञानी विश्ववन्दितः वज्रदेहो रुद्रमूर्ति दग्धलङ्कावरप्रदः इन्द्रजिद्भयकर्ता च रावणस्य भयङ्करः कुम्भकर्णस्य भयदो रमादासः कपीश्वरः लक्ष्मणानन्दकरो देवः कपिसैन्यस्य रक्षकः सुग्रीवा सचिवो मन्त्री पर्वतोत्पाटनो प्रभुः आजन ब्रह्मचारी च गंभीरध्वनिभीतिदः सर्वेषोज्वरहारी च ग्रहकूटविनाशकः ढाकिनी ध्वंसकत्सर्वा भूतप्रेतविदारणः विषहर्ता च विभवो नित्यः सर्वजगत्प्रभुः भगवान् कुण्डलीदण्डी स्वर्णयज्ञोपवीतधृत अग्निगर्भः स्वर्णकान्तिः द्विभुजस्तु कृताञ्जलिः ब्रह्मास्त्रवारणः शान्तो ब्रह्मण्यो ब्रह्मरूपधृत शत्रुहन्ता कार्यदक्षो ललाटाक्षो परेश्वरः लङ्कोद्वीपो महाकायः रणशूरो मितप्रभः वायुवेगी मनोवेगी गरुडस्य समोजसे महात्मा विष्णुभक्तश्च भक्ताभीष्टफलप्रदः संजीविनी समाहर्ता सच्चिदानन्दविग्रहः त्रिमूर्ति पुण्डरीकाक्षो विश्वजिद्विश्वभावनः विश्वहर्ता विश्वकर्ता भवदुःखैकभेषजः वह्नितेजो महाशान्तो चन्द्रस्य सदृशो भवः सेतुकर्ता कार्यदक्षो भक्तपोषणतत्परः महायोगी महाधैर्यो महाबलपराक्रमः अक्षहन्ता राक्षसघ्नो धूम्राक्षवधकृन्मुने ग्रस्तसूर्यो शास्त्रवेत्ता वायुपुत्रः प्रतापवान् तपस्वी धर्मनिरतो
कालनेमी वदोद्यमः छायाहर्ता दिव्यदेहो पावनः पुण्यकृत्सिवः लङ्काभयप्रदो धीरो मुक्ताहारविभूषितः मुक्तिदो भुक्तिदश्चैव शक्तिदः शङ्करस्तथा हरिर्निरञ्जनो नित्यो सर्वपुण्यफलप्रदः इतीदं श्रीहरिः पुण्यं नामाष्टोत्तरशतं पठनाश्रवणान्मर्त्यः जीवन्मुक्तो भवेद्रिवा। ॐ हनुमान् स्थिरकीर्तिश्च तृणीकृतजगत्त्रयः सुरपूज्यः सुरश्रेष्ठो सर्वाधीशः सुखप्रदः ज्ञानप्रदो ज्ञानगम्यो विज्ञानी विश्ववन्दितः वज्रदेहो रुद्रमूर्ति दग्धलङ्कावरप्रदः इन्द्रजिद्भयकर्ता च रावणस्य भयङ्करः कुम्भकर्णस्य भयदो रमादासः कपीश्वरः लक्ष्मणानन्दकरो देवः कपिसैन्यस्य रक्षकः सुग्रीवा सचिवो मन्त्री पर्वतोत्पाटनो प्रभुः आजन ब्रह्मचारी च गम्भीरध्वनिभीतिदः सर्वेषोज्वरहारी च ग्रहकूटविनाशकः ढाकिनी ध्वंसकत्सर्वा भूतप्रेतविदारणः विषहर्ता च विभवो नित्यः सर्वजगत्प्रभुः भगवान् कुण्डलीदण्डी स्वर्णयज्ञोपवीतधृत अग्निगर्भः स्वर्णकान्तिः द्विभुजस्तु कृताञ्जलिः ब्रह्मास्त्रवारणः शान्तो ब्रह्मण्यो ब्रह्मरूपधृत शत्रुहन्ता कार्यदक्षो ललाटाक्षो परेश्वरः लङ्कोद्दीपो महाकायः रणशूरो मितप्रभः वायुवेगी मनोवेगी गरुडस्य समोजसे महात्मा विष्णुभक्तश्च भक्ताभीष्टफलप्रदः सञ्जीविनी समाहर्ता सच्चिदानन्दविग्रहः त्रिमूर्ति पुण्डरीकाक्षो विश्वजिद्विश्वभावनः विश्वहर्ता विश्वकर्ता भवदुःखैकभेषजः वह्नितेजो महाशान्तो चन्द्रस्य सदृशो भवः सेतुकर्ता कार्यदक्षो भक्तपोषणतत्परः महायोगी महाधैर्यो महाबलपराक्रमः अक्षहन्ता राक्षसघ्नो धूम्राक्षवधकृन्मुने ग्रस्तसूर्यो शास्त्रवेत्ता वायुपुत्रः प्रतापवान् तपस्वी धर्मनिरतो कालनेमी वदोद्यमः छायाहर्ता दिव्यदेहो पावनः पुण्यकृत्सिवः लङ्काभयप्रदो धीरो मुक्ताहारविभूषितः मुक्तिदो भुक्तिदश्चैव शक्तिदः शङ्करस्तथा हरिर्निरञ्जनो नित्यो सर्वपुण्यफलप्रदः इतीदं श्रीहरिः पुण्यं नामाष्टोत्तरशतं पठनाश्रवणान्मर्त्यः जीवन्मुक्तो भवेद्रिवा। ॐ हनुमान् स्थिरकीर्तिश्च तृणीकृतजगत्त्रयः सुरपूज्यः सुरश्रेष्ठो सर्वाधीशः सुखप्रदः ज्ञानप्रदो ज्ञानगम्यो विज्ञानी विश्ववन्दितः वज्रदेहो रुद्रमूर्ति दग्धलङ्कावरप्रदः इन्द्रजिद्भयकर्ता च रावणस्य भयङ्करः कुम्भकर्णस्य भयदो रमादासः कपीश्वरः लक्ष्मणानन्दकरो देवः कपिसैन्यस्य रक्षकः सुग्रीवा सचिवो मन्त्री पर्वतोत्पाटनो प्रभुः आजन ब्रह्मचारी च गम्भीरध्वनिभीतिदः सर्वेषोज्वरहारी च ग्रहकूटविनाशकः ढाकिनी ध्वंसकत्सर्वा भूतप्रेतविदारणः विषहर्ता च विभवो नित्यः सर्वजगत्प्रभुः भगवान् कुण्डलीदण्डी स्वर्णयज्ञोपवीतधृत अग्निगर्भः स्वर्णकान्तिः
द्विभुजस्तु कृताञ्जलिः ब्रह्मास्त्रवारणः शान्तो ब्रह्मण्यो ब्रह्मरूपधृत शत्रुहन्ता कार्यदक्षो ललाटाक्षो परेश्वरः लङ्कोद्दीपो महाकायः रणशूरो मितप्रभः वायुवेगी मनोवेगी गरुडस्य समोजसे महात्मा विष्णुभक्तश्च भक्ताभीष्टफलप्रदः सञ्जीविनी समाहरता सच्चिदानन्दविग्रहः त्रिमूर्ति पुण्डरीकाक्षो विश्वजिद्विश्वभावनः विश्वहर्ता विश्वकर्ता भवदुःखैकभेषजः वह्नितेजो महाशान्तो चन्द्रस्य सदृशो भवः सेतुकर्ता कार्यदक्षो भक्तपोषणतत्परः महायोगी महाधैर्यो महाबलपराक्रमः अक्षहन्ता राक्षसघ्नो धूम्राक्षवधकृन्मुने ग्रस्तसूर्यो शास्त्रवेत्ता वायुपुत्रः प्रतापवान् तपस्वी धर्मनिरतो कालनेमी वदोद्यमः छायाहर्ता दिव्यदेहो पावनः पुण्यकृत्शिवः लङ्काभयप्रदो धीरो मुक्ताहारविभूषितः मुक्तिदो भुक्तिदश्चैव शक्तिदः शङ्करस्तथा हरिर्निरञ्जनो नित्यो सर्वपुण्यफलप्रदः इतीदं श्रीहरिः पुण्य नामाष्टोत्तरशतम् पठनाश्रवणान्मर्त्यः जीवन्मुक्तो भवेद्रिवा ॐ हनुमान् स्थिरकीर्तिश्च तृणीकृतजगत्त्रयः सुरपूज्यः सुरश्रेष्ठो सर्वाधीशः सुखप्रदः ज्ञानप्रदो ज्ञानगम्यो विज्ञानी विश्ववन्दितः वज्रदेहो रुद्रमूर्ति दग्धलङ्कावरप्रदः इन्द्रजिद्भयकर्ता च रावणस्य भयङ्करः कुम्भकर्णस्य भयदो रमादासः कपीश्वरः लक्ष्मणानन्दकरो देवः कपिसैन्यस्य रक्षकः सुग्रीवा सचिवो मन्त्री पर्वतोत्पाटनो प्रभुः आजन ब्रह्मचारी च गम्भीरध्वनिभीतिदः सर्वेषोज्वरहारी च ग्रहकूटविनाशकः ढाकिनी ध्वंसकत्सर्वा भूतप्रेतविदारणः विषहर्ता च विभवो नित्यः सर्वजगत्प्रभुः भगवान् कुण्डलीदण्डी स्वर्णयज्ञोपवीतधृत अग्निगर्भः स्वर्णकान्तिः द्विभुजस्तु कृताञ्जलिः ब्रह्मास्त्रवारणः शान्तो ब्रह्मण्यो ब्रह्मरूपधृत शत्रुहन्ता कार्यदक्षो ललाटाक्षो परेश्वरः लङ्कोद्दीपो महाकायः रणशूरो मितप्रभः वायुवेगी मनोवेगी गरुडस्य समोजसे महात्मा विष्णुभक्तश्च भक्ताभीष्टफलप्रदः सञ्जीविनी समाहरता सच्चिदानन्दविग्रहः त्रिमूर्ति पुण्डरीकाक्षो विश्वजिद्विश्वभावनः विश्वहर्ता विश्वकर्ता भवदुःखैकभेषजः वह्नितेजो महाशान्तो चन्द्रस्य सदृशो भवः सेतुकर्ता कार्यदक्षो भक्तपोषणतत्परः महायोगी महाधैर्यो महाबलपराक्रमः अक्षहन्ता राक्षसघ्नो धूम्राक्षवधकृन्मुने ग्रस्तसूर्यो शास्त्रवेत्ता वायुपुत्रः प्रतापवान् तपस्वी धर्मनिरतो कालनेमी वदोद्यमः छायाहर्ता दिव्यदेहो पावनः पुण्यकृत्शिवः लङ्काभयप्रदो धीरो मुक्ताहारविभूषितः मुक्तिदो भुक्तिदश्चैव शक्तिदः शङ्करस्तथा हरिर्निरञ्जनो नित्यो सर्वपुण्यफलप्रदः इतीदं श्रीहरिः पुण्य नामाष्टोत्तरशतम्
पठनाश्रवणान्मर्त्यः जीवन्मुक्तो भवेद्रिवा। ॐ हनुमान् स्थिरकीर्तिश्च तृणीकृतजगत्त्रयः सुरपूज्यस्सुरश्रेष्ठो सर्वाधीशः सुखप्रदः ज्ञानप्रदो ज्ञानगम्यो विज्ञानी विश्ववन्दितः वज्रदेहो रुद्रमूर्ति दग्धलङ्कावरप्रदः इन्द्रजिद्भयकर्ता च रावणस्य भयङ्करः कुम्भकर्णस्य भयदो रमादासः कपीश्वरः लक्ष्मणानन्दकरो देवः कपिसैन्यस्य रक्षकः सुग्रीवा सचिवो मन्त्री पर्वतोत्पाटनो प्रभुः आजन ब्रह्मचारी च गम्भीरध्वनिभीतिदः सर्वेषोज्वरहारी च ग्रहकूटविनाशकः ढाकिनी ध्वंसकत्सर्वा भूतप्रेतविदारणः विषहर्ता च विभवो नित्यः सर्वजगत्प्रभुः भगवान् कुण्डलीदण्डी स्वर्णयज्ञोपवीतधृत अग्निगर्भः स्वर्णकान्तिः द्विभुजस्तु कृताञ्जलिः ब्रह्मास्त्रवारणः शान्तो ब्रह्मण्यो ब्रह्मरूपधृत शत्रुहन्ता कार्यदक्षो ललाटाक्षो परेश्वरः लङ्कोद्दीपो महाकायः रणशूरो मितप्रभः वायुवेगी मनोवेगी गरुडस्य समोजसे महात्मा विष्णुभक्तश्च भक्ताभीष्टफलप्रदः सञ्जीविनी समाहर्ता सच्चिदानन्दविग्रहः त्रिमूर्ति पुण्डरीकाक्षो विश्वजिद्विश्वभावनः विश्वहर्ता विश्वकर्ता भवदुःखैकभेषजः वह्नितेजो महाशान्तो चन्द्रस्य सदृशो भवः सेतुकर्ता कार्यदक्षो भक्तपोषणतत्परः महायोगी महाधैर्यो महाबलपराक्रमः अक्षहन्ता राक्षसघ्नो धूम्राक्षवधकृन्मुने ग्रस्तसूर्यो शास्त्रवेत्ता वायुपुत्रः प्रतापवान् तपस्वी धर्मनिरतो कालनेमी वधोद्यमः छायाहर्ता दिव्यदेहो पावनः पुण्यकृत्शिवः लङ्काभयप्रदो धीरो मुक्ताहारविभूषितः मुक्तिदो भुक्तिदश्चैव शक्तिदः शङ्करस्तथा हरिर्निरञ्जनो नित्यो सर्वपुण्यफलप्रदः इतीदं श्रीहरिः पुण्य नामाष्टोत्तरशतं पठनाश्रवणान्मर्त्यः जीवन्मुक्तो भवेद्रिवा। ॐ हनुमान् स्थिरकीर्तिश्च तृणीकृतजगत्त्रयः सुरपूज्यस्सुरश्रेष्ठो सर्वाधीशः सुखप्रदः ज्ञानप्रदो ज्ञानगम्यो विज्ञानी विश्ववन्दितः वज्रदेहो रुद्रमूर्ति दग्धलङ्कावरप्रदः इन्द्रजिद्भयकर्ता च रावणस्य भयङ्करः कुम्भकर्णस्य भयदो रमादासः कपीश्वरः लक्ष्मणानन्दकरो देवः कपिसैन्यस्य रक्षकः सुग्रीवा सचिवो मन्त्री पर्वतोत्पाटनो प्रभुः आजन ब्रह्मचारी च गम्भीरध्वनिभीतिदः सर्वेषोज्वरहारी च ग्रहकूटविनाशकः ढाकिनी ध्वंसकत्सर्वा भूतप्रेतविदारणः विषहर्ता च विभवो नित्यः सर्वजगत्प्रभुः भगवान् कुण्डलीदण्डी स्वर्णयज्ञोपवीतधृत अग्निगर्भः स्वर्णकान्तिः द्विभुजस्तु कृताञ्जलिः ब्रह्मास्त्रवारणः शान्तो ब्रह्मण्यो ब्रह्मरूपधृत शत्रुहन्ता कार्यदक्षो ललाटाक्षो परेश्वरः लङ्कोद्दीपो महाकायः रणशूरो मितप्रभः वायुवेगी मनोवेगी गरुडस्य समोजसे महात्मा विष्णुभक्तश्च
भक्ताभीष्टफलप्रदः संजीविनी समाहर्ता सच्चिदानन्दविग्रहः त्रिमूर्ति पुण्डरीकाक्षो विश्वजिद् विश्वभावनः विश्वहर्ता विश्वकर्ता भवदुःखैकभेषजः वह्नितेजो महाशान्तो चन्द्रस्य सदृशो भवः सेतुकर्ता कार्यदक्षो भक्तपोषणतत्परः महायोगी महाधैर्यो महाबलपराक्रमः अक्षहन्ता राक्षसघ्नो धूम्राक्षवधकृन्मुने ग्रस्तसूर्यो शास्त्रवेत्ता वायुपुत्रः प्रतापवान् तपस्वी धर्मनिरतो कालनेमी वदोद्यमः छायाहर्ता दिव्यदेहो पावनः पुण्यकृत्शिवः लङ्काभयप्रदो धीरो मुक्ताहारविभूषितः मुक्तिदो भुक्तिदश्चैव शक्तिदः शङ्करस्तथा हरिर्निरञ्जनो नित्यो सर्वपुण्यफलप्रदः इतीदं श्रीहरिः पुण्य नामाष्टोत्तरशतम् पठनाश्रवणान्मर्त्यः जीवन्मुक्तो भवेद्रिवा। ॐ हनुमान् स्थिरकीर्तिश्च तृणीकृतजगत्त्रयः सुरपूज्यः सुरश्रेष्ठो सर्वाधीशः सुखप्रदः ज्ञानप्रदो ज्ञानगम्यो विज्ञानी विश्ववन्दितः वज्रदेहो रुद्रमूर्ति दग्धलङ्कावरप्रदः इन्द्रजिद्भयकर्ता च रावणस्य भयङ्करः कुम्भकर्णस्य भयदो रमादासः कपीश्वरः लक्ष्मणानन्दकरो देवः कपिसैन्यस्य रक्षकः सुग्रीवा सचिवो मन्त्री पर्वतोत्पाटनो प्रभुः आजन ब्रह्मचारी च गम्भीरध्वनिभीतिदः सर्वेषोज्वरहारी च ग्रहकूटविनाशकः ढाकिनी ध्वंसकत्सर्वा भूतप्रेतविदारणः विषहर्ता च विभवो नित्यः सर्वजगत्प्रभुः भगवान् कुण्डलीदण्डी स्वर्णयज्ञोपवीतधृत अग्निगर्भः स्वर्णकान्तिः द्विभुजस्तु कृताञ्जलिः ब्रह्मास्त्रवारणः शान्तो ब्रह्मण्यो ब्रह्मरूपधृत शत्रुहन्ता कार्यदक्षो ललाटाक्षो परेश्वरः लङ्कोद्वीपो महाकायः रणशूरो मितप्रभः वायुवेगी मनोवेगी गरुडस्य समोजसे महात्मा विष्णुभक्तश्च भक्ताभीष्टफलप्रदः संजीविनी समाहर्ता सच्चिदानन्दविग्रहः त्रिमूर्ति पुण्डरीकाक्षो विश्वजिद् विश्वभावनः विश्वहर्ता विश्वकर्ता भवदुःखैकभेषजः वह्नितेजो महाशान्तो चन्द्रस्य सदृशो भवः सेतुकर्ता कार्यदक्षो भक्तपोषणतत्परः महायोगी महाधैर्यो महाबलपराक्रमः अक्षहन्ता राक्षसघ्नो धूम्राक्षवधकृन्मुने ग्रस्तसूर्यो शास्त्रवेत्ता वायुपुत्रः प्रतापवान् तपस्वी धर्मनिरतो कालनेमी वदोद्यमः छायाहर्ता दिव्यदेहो पावनः पुण्यकृत्शिवः लङ्काभयप्रदो धीरो मुक्ताहारविभूषितः मुक्तिदो भुक्तिदश्चैव शक्तिदः शङ्करस्तथा हरिर्निरञ्जनो नित्यो सर्वपुण्यफलप्रदः इतीदं श्रीहरिः पुण्य नामाष्टोत्तरशतम् पठनाश्रवणान्मर्त्यः जीवन्मुक्तो भवेद्रिवा। ॐ हनुमान् स्थिरकीर्तिश्च तृणीकृतजगत्त्रयः सुरपूज्यः सुरश्रेष्ठो सर्वाधीशः सुखप्रदः ज्ञानप्रदो ज्ञानगम्यो विज्ञानी विश्ववन्दितः वज्रदेहो रुद्रमूर्ति दग्धलङ्कावरप्रदः
इंद्रजिद्भयकर्ता च रावणस्य भयङ्करः कुम्भकर्णस्य भयदो रमादासः कपीश्वरः लक्ष्मणानन्दकरो देवः कपिसैन्यस्य रक्षकः सुग्रीवा सचिवो मन्त्री पर्वतोत्पाटनो प्रभुः आजन ब्रह्मचारी च गम्भीरध्वनिभीतिदः सर्वेषोज्वरहारी च ग्रहकूटविनाशकः ढाकिनी ध्वंसकत्सर्वा भूतप्रेतविदारणः विषहर्ता च विभवो नित्यः सर्वजगत्प्रभुः भगवान् कुण्डलीदण्डी स्वर्णयज्ञोपवीतधृत अग्निगर्भः स्वर्णकान्तिः द्विभुजस्तु कृताञ्जलिः ब्रह्मास्त्रवारणः शान्तो ब्रह्मण्यो ब्रह्मरूपधृत शत्रुहन्ता कार्यदक्षो ललाटाक्षो परेश्वरः लङ्कोद्दीपो महाकायः रणशूरो मितप्रभः वायुवेगी मनोवेगी गरुडस्य समोजसे महात्मा विष्णुभक्तश्च भक्ताभीष्टफलप्रदः सञ्जीविनी समाहर्ता सच्चिदानन्दविग्रहः त्रिमूर्ति पुण्डरीकाक्षो विश्वजिद्विश्वभावनः विश्वहर्ता विश्वकर्ता भवदुःखैकभेषजः वह्नितेजो महाशान्तो चन्द्रस्य सदृशो भवः सेतुकर्ता कार्यदक्षो भक्तपोषणतत्परः महायोगी महाधैर्यो महाबलपराक्रमः अक्षहन्ता राक्षसघ्नो धूम्राक्षवधकृन्मुने ग्रस्तसूर्यो शास्त्रवेत्ता वायुपुत्रः प्रतापवान् तपस्वी धर्मनिरतो कालनेमी वदोद्यमः छायाहर्ता दिव्यदेहो पावनः पुण्यकृत्शिवः लङ्काभयप्रदो धीरो मुक्ताहारविभूषितः मुक्तिदो भुक्तिदश्चैव शक्तिदः शङ्करस्तथा हरिर्निरञ्जनो नित्यो सर्वपुण्यफलप्रदः इतीदं श्रीहरिः पुण्य नामाष्टोत्तरशतं पठनाश्रवणान्मर्त्यः जीवन्मुक्तो भवेद्रिवा ॐ हनुमान् स्थिरकीर्तिश्च तृणीकृतजगत्त्रयः सुरपूज्यः सुरश्रेष्ठो सर्वाधीशः सुखप्रदः ज्ञानप्रदो ज्ञानगम्यो विज्ञानी विश्ववन्दितः वज्रदेहो रुद्रमूर्ति दग्धलङ्कावरप्रदः इन्द्रजिद्भयकर्ता च रावणस्य भयङ्करः कुम्भकर्णस्य भयदो रमादासः कपीश्वरः लक्ष्मणानन्दकरो देवः कपिसैन्यस्य रक्षकः सुग्रीवा सचिवो मन्त्री पर्वतोत्पाटनो प्रभुः आजन ब्रह्मचारी च गम्भीरध्वनिभीतिदः सर्वेषोज्वरहारी च ग्रहकूटविनाशकः ढाकिनी ध्वंसकत्सर्वा भूतप्रेतविदारणः विषहर्ता च विभवो नित्यः सर्वजगत्प्रभुः भगवान् कुण्डलीदण्डी स्वर्णयज्ञोपवीतधृत अग्निगर्भः स्वर्णकान्तिः द्विभुजस्तु कृताञ्जलिः ब्रह्मास्त्रवारणः शान्तो ब्रह्मण्यो ब्रह्मरूपधृत शत्रुहन्ता कार्यदक्षो ललाटाक्षो परेश्वरः लङ्कोद्दीपो महाकायः रणशूरो मितप्रभः वायुवेगी मनोवेगी गरुडस्य समोजसे महात्मा विष्णुभक्तश्च भक्ताभीष्टफलप्रदः सञ्जीविनी समाहर्ता सच्चिदानन्दविग्रहः त्रिमूर्ति पुण्डरीकाक्षो विश्वजिद्विश्वभावनः विश्वहर्ता विश्वकर्ता भवदुःखैकभेषजः वह्नितेजो महाशान्तो चन्द्रस्य सदृशो भवः सेतुकर्ता कार्यदक्षो
भक्तपोषणतत्परः महायोगी महाधैर्यो महाबलपराक्रमः अक्षहन्ता राक्षसघ्नो धूम्राक्षवधकृन्मुने ग्रस्तसूर्यो शास्त्रवेत्ता वायुपुत्रः प्रतापवान् तपस्वी धर्मनिरतो कालनेमी वधोद्यमः छायाहर्ता दिव्यदेहो पावनः पुण्यकृत्शिवः लङ्काभयप्रदो धीरो मुक्ताहारविभूषितः मुक्तिदो भुक्तिदश्चैव शक्तिदः शङ्करस्तथा हरिर्निरञ्जनो नित्यो सर्वपुण्यफलप्रदः इतीदं श्रीहरिः पुण्य नामाष्टोत्तरशतं पठनाश्रवणान्मर्त्यः जीवन्मुक्तो भवेद्रिवा ॐ हनुमान् स्थिरकीर्तिश्च तृणीकृतजगत्त्रयः सुरपूज्यः सुरश्रेष्ठो सर्वाधीशः सुखप्रदः ज्ञानप्रदो ज्ञानगम्यो विज्ञानी विश्ववन्दितः वज्रदेहो रुद्रमूर्ति दग्धलङ्कावरप्रदः इन्द्रजिद्भयकर्ता च रावणस्य भयङ्करः कुम्भकर्णस्य भयदो रमादासः कपीश्वरः लक्ष्मणानन्दकरो देवः कपिसैन्यस्य रक्षकः सुग्रीवा सचिवो मन्त्री पर्वतोत्पाटनो प्रभुः आजन ब्रह्मचारी च गम्भीरध्वनिभीतिदः सर्वेष्वज्वरहारी च ग्रहकूटविनाशकः ढाकिनी ध्वंसकत्सर्वा भूतप्रेतविदारणः विषहर्ता च विभवो नित्यः सर्वजगत्प्रभुः भगवान् कुण्डलीदण्डी स्वर्णयज्ञोपवीतधृत अग्निगर्भः स्वर्णकान्तिः द्विभुजस्तु कृताञ्जलिः ब्रह्मास्त्रवारणः शान्तो ब्रह्मण्यो ब्रह्मरूपधृत शत्रुहन्ता कार्यदक्षो ललाटाक्षो परेश्वरः लङ्कोद्वीपो महाकायः रणशूरो मितप्रभः वायुवेगी मनोवेगी गरुडस्य समोजसे महात्मा विष्णुभक्तश्च भक्ताभीष्टफलप्रदः सञ्जीविनी समाहर्ता सच्चिदानन्दविग्रहः त्रिमूर्ति पुण्डरीकाक्षो विश्वजिद्विश्वभावनः विश्वहर्ता विश्वकर्ता भवदुःखैकभेषजः वह्नितेजो महाशान्तो चन्द्रस्य सदृशो भवः सेतुकर्ता कार्यदक्षो भक्तपोषणतत्परः महायोगी महाधैर्यो महाबलपराक्रमः अक्षहन्ता राक्षसघ्नो धूम्राक्षवधकृन्मुने ग्रस्तसूर्यो शास्त्रवेत्ता वायुपुत्रः प्रतापवान् तपस्वी धर्मनिरतो कालनेमी वधोद्यमः छायाहर्ता दिव्यदेहो पावनः पुण्यकृत्शिवः लङ्काभयप्रदो धीरो मुक्ताहारविभूषितः मुक्तिदो भुक्तिदश्चैव शक्तिदः शङ्करस्तथा हरिर्निरञ्जनो नित्यो सर्वपुण्यफलप्रदः इतीदं श्रीहरिः पुण्य नामाष्टोत्तरशतं पठनाश्रवणान्मर्त्यः जीवन्मुक्तो भवेद्रिवा ॐ हनुमान् स्थिरकीर्तिश्च तृणीकृतजगत्त्रयः सुरपूज्यः सुरश्रेष्ठो सर्वाधीशः सुखप्रदः ज्ञानप्रदो ज्ञानगम्यो विज्ञानी विश्ववन्दितः वज्रदेहो रुद्रमूर्ति दग्धलङ्कावरप्रदः इन्द्रजिद्भयकर्ता च रावणस्य भयङ्करः कुम्भकर्णस्य भयदो रमादासः कपीश्वरः लक्ष्मणानन्दकरो देवः कपिसैन्यस्य रक्षकः सुग्रीवा सचिवो मन्त्री पर्वतोत्पाटनो प्रभुः आजन ब्रह्मचारी च गम्भीरध्वनिभीतिदः
सर्वेषोज्वरहारी च ग्रहकूटविनाशकः ढाकिनी ध्वंसकत्सर्वा भूतप्रेतविदारणः विषहर्ता च विभवो नित्यः सर्वजगत्प्रभुः भगवान् कुण्डलीदण्डी स्वर्णयज्ञोपवीतधृत अग्निगर्भः स्वर्णकान्तिः द्विभुजस्तु कृताञ्जलिः ब्रह्मास्त्रवारणः शान्तो ब्रह्मण्यो ब्रह्मरूपधृत शत्रुहन्ता कार्यदक्षो ललाटाक्षो परेश्वरः लङ्कोद्वीपो महाकायः रणशूरो मितप्रभः वायुवेगी मनोवेगी गरुडस्य समोजसे महात्मा विष्णुभक्तश्च भक्ताभीष्टफलप्रदः सञ्जीविनी समाहरता सच्चिदानन्दविग्रहः त्रिमूर्ति पुण्डरीकाक्षो विश्वजिद्विश्वभावनः विश्वहर्ता विश्वकर्ता भवदुःखैकभेषजः वह्नितेजो महाशान्तो चन्द्रस्य सदृशो भवः सेतुकर्ता कार्यदक्षो भक्तपोषणतत्परः महायोगी महाधैर्यो महाबलपराक्रमः अक्षहन्ता राक्षसघ्नो धूम्राक्षवधकृन्मुने ग्रस्तसूर्यो शास्त्रवेत्ता वायुपुत्रः प्रतापवान् तपस्वी धर्मनिरतो कालनेमी वदोद्यमः छायाहर्ता दिव्यदेहो पावनः पुण्यकृत्शिवः लङ्काभयप्रदो धीरो मुक्ताहारविभूषितः मुक्तिदो भुक्तिदश्चैव शक्तिदः शङ्करस्तथा हरिर्निरञ्जनो नित्यो सर्वपुण्यफलप्रदः इतीदं श्रीहरिः पुण्यं नामाष्टोत्तरशतम् पठनाश्रवणान्मर्त्यः जीवन्मुक्तो भवेद्रिवा ॐ हनुमान् स्थिरकीर्तिश्च तृणीकृतजगत्त्रयः सुरपूज्यस्सुरश्रेष्ठो सर्वाधीशः सुखप्रदः ज्ञानप्रदो ज्ञानगम्यो विज्ञानी विश्ववन्दितः वज्रदेहो रुद्रमूर्ति दग्धलङ्कावरप्रदः इन्द्रजिद्भयकर्ता च रावणस्य भयङ्करः कुम्भकर्णस्य भयदो रमादासः कपीश्वरः लक्ष्मणानन्दकरो देवः कपिसैन्यस्य रक्षकः सुग्रीवा सचिवो मन्त्री पर्वतोत्पाटनो प्रभुः आजन ब्रह्मचारी च गम्भीरध्वनिभीतिदः सर्वेषोज्वरहारी च ग्रहकूटविनाशकः ढाकिनी ध्वंसकत्सर्वा भूतप्रेतविदारणः विषहर्ता च विभवो नित्यः सर्वजगत्प्रभुः भगवान् कुण्डलीदण्डी स्वर्णयज्ञोपवीतधृत अग्निगर्भः स्वर्णकान्तिः द्विभुजस्तु कृताञ्जलिः ब्रह्मास्त्रवारणः शान्तो ब्रह्मण्यो ब्रह्मरूपधृत शत्रुहन्ता कार्यदक्षो ललाटाक्षो परेश्वरः लङ्कोद्वीपो महाकायः रणशूरो मितप्रभः वायुवेगी मनोवेगी गरुडस्य समोजसे महात्मा विष्णुभक्तश्च भक्ताभीष्टफलप्रदः सञ्जीविनी समाहरता सच्चिदानन्दविग्रहः त्रिमूर्ति पुण्डरीकाक्षो विश्वजिद्विश्वभावनः विश्वहर्ता विश्वकर्ता भवदुःखैकभेषजः वह्नितेजो महाशान्तो चन्द्रस्य सदृशो भवः सेतुकर्ता कार्यदक्षो भक्तपोषणतत्परः महायोगी महाधैर्यो महाबलपराक्रमः अक्षहन्ता राक्षसघ्नो धूम्राक्षवधकृन्मुने ग्रस्तसूर्यो शास्त्रवेत्ता वायुपुत्रः प्रतापवान् तपस्वी धर्मनिरतो कालनेमी वदोद्यमः छायाहर्ता दिव्यदेहो
पावनः पुण्यकृत् शिवः लङ्काभयप्रदो धीरो मुक्ताहारविभूषितः मुक्तिदो भुक्तिदश्चैव शक्तिदः शङ्करस्तथा हरिर्निरञ्जनो नित्यो सर्वपुण्यफलप्रदः इतीदं श्रीहरिः पुण्यं नामाष्टोत्तरशतं पठनाश्रवणान्मर्त्यः जीवन्मुक्तो भवेद्रिवा। ॐ हनुमान् स्थिरकीर्तिश्च तृणीकृतजगत्त्रयः सुरपूज्यः सुरश्रेष्ठो सर्वाधीशः सुखप्रदः ज्ञानप्रदो ज्ञानगम्यो विज्ञानी विश्ववन्दितः वज्रदेहो रुद्रमूर्ति दग्धलङ्कावरप्रदः इन्द्रजिद्भयकर्ता च रावणस्य भयङ्करः कुम्भकर्णस्य भयदो रमादासः कपीश्वरः लक्ष्मणानन्दकरो देवः कपिसैन्यस्य रक्षकः सुग्रीवा सचिवो मन्त्री पर्वतोत्पाटनो प्रभुः आजन ब्रह्मचारी च गम्भीरध्वनिभीतिदः सर्वेषोज्वरहारी च ग्रहकूटविनाशकः ढाकिनी ध्वंसकत्सर्वा भूतप्रेतविदारणः विषहर्ता च विभवो नित्यः सर्वजगत्प्रभुः भगवान् कुण्डलीदण्डी स्वर्णयज्ञोपवीतधृत अग्निगर्भः स्वर्णकान्तिः द्विभुजस्तु कृताञ्जलिः ब्रह्मास्त्रवारणः शान्तो ब्रह्मण्यो ब्रह्मरूपधृत शत्रुहन्ता कार्यदक्षो ललाटाक्षो परेश्वरः लङ्कोद्दीपो महाकायः रणशूरो मितप्रभः वायुवेगी मनोवेगी गरुडस्य समोजसे महात्मा विष्णुभक्तश्च भक्ताभीष्टफलप्रदः सञ्जीविनी समाहर्ता सच्चिदानन्दविग्रहः त्रिमूर्ति पुण्डरीकाक्षो विश्वजिद्विश्वभावनः विश्वहर्ता विश्वकर्ता भवदुःखैकभेषजः वह्नितेजो महाशान्तो चन्द्रस्य सदृशो भवः सेतुकर्ता कार्यदक्षो भक्तपोषणतत्परः महायोगी महाधैर्यो महाबलपराक्रमः अक्षहन्ता राक्षसघ्नो धूम्राक्षवधकृन्मुने ग्रस्तसूर्यो शास्त्रवेत्ता वायुपुत्रः प्रतापवान् तपस्वी धर्मनिरतो कालनेमी वधोद्यमः छायाहर्ता दिव्यदेहो पावनः पुण्यकृत् शिवः लङ्काभयप्रदो धीरो मुक्ताहारविभूषितः मुक्तिदो भुक्तिदश्चैव शक्तिदः शङ्करस्तथा हरिर्निरञ्जनो नित्यो सर्वपुण्यफलप्रदः इतीदं श्रीहरिः पुण्यं नामाष्टोत्तरशतं पठनाश्रवणान्मर्त्यः जीवन्मुक्तो भवेद्रिवा। ॐ हनुमान् स्थिरकीर्तिश्च तृणीकृतजगत्त्रयः सुरपूज्यः सुरश्रेष्ठो सर्वाधीशः सुखप्रदः ज्ञानप्रदो ज्ञानगम्यो विज्ञानी विश्ववन्दितः वज्रदेहो रुद्रमूर्ति दग्धलङ्कावरप्रदः इन्द्रजिद्भयकर्ता च रावणस्य भयङ्करः कुम्भकर्णस्य भयदो रमादासः कपीश्वरः लक्ष्मणानन्दकरो देवः कपिसैन्यस्य रक्षकः सुग्रीवा सचिवो मन्त्री पर्वतोत्पाटनो प्रभुः आजन ब्रह्मचारी च गम्भीरध्वनिभीतिदः सर्वेषोज्वरहारी च ग्रहकूटविनाशकः ढाकिनी ध्वंसकत्सर्वा भूतप्रेतविदारणः विषहर्ता च विभवो नित्यः सर्वजगत्प्रभुः भगवान् कुण्डलीदण्डी स्वर्णयज्ञोपवीतधृत अग्निगर्भः स्वर्णकान्तिः द्विभुजस्तु कृताञ्जलिः ब्रह्मास्त्रवारणः शान्तो
ब्रह्मण्यो ब्रह्मरूपधृत शत्रुहन्ता कार्यदक्षो ललाटाक्षो परेश्वरः लङ्कोद्दीपो महाकायः रणशूरो मितप्रभः वायुवेगी मनोवेगी गरुडस्य समोजसे महात्मा विष्णुभक्तश्च भक्ताभीष्टफलप्रदः संजीविनी समाहर्ता सच्चिदानन्दविग्रहः त्रिमूर्ति पुण्डरीकाक्षो विश्वजिद्विश्वभावनः विश्वहर्ता विश्वकर्ता भवदुःखैकभेषजः वह्नितेजो महाशान्तो चन्द्रस्य सदृशो भवः सेतुकर्ता कार्यदक्षो भक्तपोषणतत्परः महायोगी महाधैर्यो महाबलपराक्रमः अक्षहन्ता राक्षसघ्नो धूम्राक्षवधकृन्मुने ग्रस्तसूर्यो शास्त्रवेत्ता वायुपुत्रः प्रतापवान् तपस्वी धर्मनिरतो कालनेमी वधोद्यमः छायाहर्ता दिव्यदेहो पावनः पुण्यकृत्शिवः लङ्काभयप्रदो धीरो मुक्ताहारविभूषितः मुक्तिदो भुक्तिदश्चैव शक्तिदः शङ्करस्तथा हरिर्निरञ्जनो नित्यो सर्वपुण्यफलप्रदः इतीदं श्रीहरिः पुण्य नामाष्टोत्तरशतम् पठनाश्रवणान्मर्त्यः जीवन्मुक्तो भवेद्रिवा ॐ हनुमान् स्थिरकीर्तिश्च तृणीकृतजगत्त्रयः सुरपूज्यसुरश्रेष्ठो सर्वाधीशः सुखप्रदः ज्ञानप्रदो ज्ञानगम्यो विज्ञानी विश्ववन्दितः वज्रदेहो रुद्रमूर्ति दग्धलङ्कावरप्रदः इन्द्रजिद्भयकर्ता च रावणस्य भयङ्करः कुम्भकर्णस्य भयदो रमादासः कपीश्वरः लक्ष्मणानन्दकरो देवः कपिसैन्यस्य रक्षकः सुग्रीवा सचिवो मन्त्री पर्वतोत्पाटनो प्रभुः आजन ब्रह्मचारी च गम्भीरध्वनिभीतिदः सर्वेषो ज्वरहारी च ग्रहकूटविनाशकः ढाकिनी ध्वंसकत्सर्वा भूतप्रेतविदारणः विषहर्ता च विभवो नित्यः सर्वजगत्प्रभुः भगवान् कुण्डलीदण्डी स्वर्णयज्ञोपवीतधृत अग्निगर्भः स्वर्णकान्तिः द्विभुजस्तु कृताञ्जलिः ब्रह्मास्त्रवारणः शान्तो ब्रह्मण्यो ब्रह्मरूपधृत शत्रुहन्ता कार्यदक्षो ललाटाक्षो परेश्वरः लङ्कोद्दीपो महाकायः रणशूरो मितप्रभः वायुवेगी मनोवेगी गरुडस्य समोजसे महात्मा विष्णुभक्तश्च भक्ताभीष्टफलप्रदः संजीविनी समाहर्ता सच्चिदानन्दविग्रहः त्रिमूर्ति पुण्डरीकाक्षो विश्वजिद्विश्वभावनः विश्वहर्ता विश्वकर्ता भवदुःखैकभेषजः वह्नितेजो महाशान्तो चन्द्रस्य सदृशो भवः सेतुकर्ता कार्यदक्षो भक्तपोषणतत्परः महायोगी महाधैर्यो महाबलपराक्रमः अक्षहन्ता राक्षसघ्नो धूम्राक्षवधकृन्मुने ग्रस्तसूर्यो शास्त्रवेत्ता वायुपुत्रः प्रतापवान् तपस्वी धर्मनिरतो कालनेमी वधोद्यमः छायाहर्ता दिव्यदेहो पावनः पुण्यकृत्शिवः लङ्काभयप्रदो धीरो मुक्ताहारविभूषितः मुक्तिदो भुक्तिदश्चैव शक्तिदः शङ्करस्तथा हरिर्निरञ्जनो नित्यो सर्वपुण्यफलप्रदः इतीदं श्रीहरिः पुण्य नामाष्टोत्तरशतम् पठनाश्रवणान्मर्त्यः जीवन्मुक्तो भवेद्रिवा
ॐ हनुमान् स्थिरकीर्तिश्च तृणीकृतजगत्त्रयः सुरपूज्यसुरश्रेष्ठो सर्वाधीशः सुखप्रदः ज्ञानप्रदो ज्ञानगम्यो विज्ञानी विश्ववन्दितः वज्रदेहो रुद्रमूर्ति दग्धलङ्कावरप्रदः इन्द्रजिद्भयकर्ता च रावणस्य भयङ्करः कुम्भकर्णस्य भयदो रमादासः कपीश्वरः लक्ष्मणानन्दकरो देवः कपिसैन्यस्य रक्षकः सुग्रीवा सचिवो मन्त्री पर्वतोत्पाटनो प्रभुः आजन ब्रह्मचारी च गम्भीरध्वनिभीतिदः सर्वेषोज्वरहारी च ग्रहकूटविनाशकः ढाकिनी ध्वंसकत्सर्वा भूतप्रेतविदारणः विषहर्ता च विभवो नित्यः सर्वजगत्प्रभुः भगवान् कुण्डलीदण्डी स्वर्णयज्ञोपवीतधृत अग्निगर्भः स्वर्णकान्तिः द्विभुजस्तु कृताञ्जलिः ब्रह्मास्त्रवारणः शान्तो ब्रह्मण्यो ब्रह्मरूपधृत शत्रुहन्ता कार्यदक्षो ललाटाक्षो परेश्वरः लङ्कोद्दीपो महाकायः रणशूरो मितप्रभः वायुवेगी मनोवेगी गरुडस्य समोजसे महात्मा विष्णुभक्तश्च भक्ताभीष्टफलप्रदः सञ्जीविनी समाहर्ता सच्चिदानन्दविग्रहः त्रिमूर्ति पुण्डरीकाक्षो विश्वजिद्विश्वभावनः विश्वहर्ता विश्वकर्ता भवदुःखैकभेषजः वह्नितेजो महाशान्तो चन्द्रस्य सदृशो भवः सेतुकर्ता कार्यदक्षो भक्तपोषणतत्परः महायोगी महाधैर्यो महाबलपराक्रमः अक्षहन्ता राक्षसघ्नो धूम्राक्षवधकृन्मुने ग्रस्तसूर्यो शास्त्रवेत्ता वायुपुत्रः प्रतापवान् तपस्वी धर्मनिरतो कालनेमी वदोद्यमः छायाहर्ता दिव्यदेहो पावनः पुण्यकृत्शिवः लङ्काभयप्रदो धीरो मुक्ताहारविभूषितः मुक्तिदो भुक्तिदश्चैव शक्तिदः शङ्करस्तथा हरिर्निरञ्जनो नित्यो सर्वपुण्यफलप्रदः इतीदं श्रीहरिः पुण्य नामाष्टोत्तरशतं पठनाश्रवणान्मर्त्यः जीवन्मुक्तो भवेद्रिवा ॐ हनुमान् स्थिरकीर्तिश्च तृणीकृतजगत्त्रयः सुरपूज्यसुरश्रेष्ठो सर्वाधीशः सुखप्रदः ज्ञानप्रदो ज्ञानगम्यो विज्ञानी विश्ववन्दितः वज्रदेहो रुद्रमूर्ति दग्धलङ्कावरप्रदः इन्द्रजिद्भयकर्ता च रावणस्य भयङ्करः कुम्भकर्णस्य भयदो रमादासः कपीश्वरः लक्ष्मणानन्दकरो देवः कपिसैन्यस्य रक्षकः सुग्रीवा सचिवो मन्त्री पर्वतोत्पाटनो प्रभुः आजन ब्रह्मचारी च गम्भीरध्वनिभीतिदः सर्वेषोज्वरहारी च ग्रहकूटविनाशकः ढाकिनी ध्वंसकत्सर्वा भूतप्रेतविदारणः विषहर्ता च विभवो नित्यः सर्वजगत्प्रभुः भगवान् कुण्डलीदण्डी स्वर्णयज्ञोपवीतधृत अग्निगर्भः स्वर्णकान्तिः द्विभुजस्तु कृताञ्जलिः ब्रह्मास्त्रवारणः शान्तो ब्रह्मण्यो ब्रह्मरूपधृत शत्रुहन्ता कार्यदक्षो ललाटाक्षो परेश्वरः लङ्कोद्दीपो महाकायः रणशूरो मितप्रभः वायुवेगी मनोवेगी गरुडस्य समोजसे महात्मा विष्णुभक्तश्च भक्ताभीष्टफलप्रदः सञ्जीविनी समाहर्ता
सच्चिदानन्दविग्रहः त्रिमूर्ति पुण्डरीकाक्षो विश्वजिद्विश्वभावनः विश्वहर्ता विश्वकर्ता भवदुःखैकभेषजः वह्नितेजो महाशान्तो चन्द्रस्य सदृशो भवः सेतुकर्ता कार्यदक्षो भक्तपोषणतत्परः महायोगी महाधैर्यो महाबलपराक्रमः अक्षहन्ता राक्षसघ्नो धूम्राक्षवधकृन्मुने ग्रस्तसूर्यो शास्त्रवेत्ता वायुपुत्रः प्रतापवान् तपस्वी धर्मनिरतो कालनेमी वदोद्यमः छायाहर्ता दिव्यदेहो पावनः पुण्यकृत्शिवः लङ्काभयप्रदो धीरो मुक्ताहारविभूषितः मुक्तिदो भुक्तिदश्चैव शक्तिद शङ्करस्तथा हरिर्निरञ्जनो नित्यो सर्वपुण्यफलप्रदः इतीदं श्रीहरिः पुण्य नामाष्टोत्तरशतम् पठनाश्रवणान्मर्त्यः जीवन्मुक्तो भवेद्रिवा ॐ हनुमान् स्थिरकीर्तिश्च तृणीकृतजगत्त्रयः सुरपूज्यः सुरश्रेष्ठो सर्वाधीशः सुखप्रदः ज्ञानप्रदो ज्ञानगम्यो विज्ञानी विश्ववन्दितः वज्रदेहो रुद्रमूर्ति दग्धलङ्कावरप्रदः इन्द्रजिद्भयकर्ता च रावणस्य भयङ्करः कुम्भकर्णस्य भयदो रमादासः कपीश्वरः लक्ष्मणानन्दकरो देवः कपिसैन्यस्य रक्षकः सुग्रीवा सचिवो मन्त्री पर्वतोत्पाटनो प्रभुः आजन्ब्रह्मचारी च गम्भीरध्वनिभीतिदः सर्वेषोज्वरहारी च ग्रहकूटविनाशकः ढाकिनी ध्वंसकत्सर्वा भूतप्रेतविदारणः विषहर्ता च विभवो नित्यः सर्वजगत्प्रभुः भगवान् कुण्डलीदण्डी स्वर्णयज्ञोपवीतधृत अग्निगर्भः स्वर्णकान्तिः द्विभुजस्तु कृताञ्जलिः ब्रह्मास्त्रवारणः शान्तो ब्रह्मण्यो ब्रह्मरूपधृत शत्रुहन्ता कार्यदक्षो ललाटाक्षो परेश्वरः लङ्कोद्वीपो महाकायः रणशूरो मितप्रभः वायुवेगी मनोवेगी गरुडस्य समोजसे महात्मा विष्णुभक्तश्च भक्ताभीष्टफलप्रदः सञ्जीविनी समाहर्ता सच्चिदानन्दविग्रहः त्रिमूर्ति पुण्डरीकाक्षो विश्वजिद्विश्वभावनः विश्वहर्ता विश्वकर्ता भवदुःखैकभेषजः वह्नितेजो महाशान्तो चन्द्रस्य सदृशो भवः सेतुकर्ता कार्यदक्षो भक्तपोषणतत्परः महायोगी महाधैर्यो महाबलपराक्रमः अक्षहन्ता राक्षसघ्नो धूम्राक्षवधकृन्मुने ग्रस्तसूर्यो शास्त्रवेत्ता वायुपुत्रः प्रतापवान् तपस्वी धर्मनिरतो कालनेमी वदोद्यमः छायाहर्ता दिव्यदेहो पावनः पुण्यकृत्शिवः लङ्काभयप्रदो धीरो मुक्ताहारविभूषितः मुक्तिदो भुक्तिदश्चैव शक्तिद शङ्करस्तथा हरिर्निरञ्जनो नित्यो सर्वपुण्यफलप्रदः इतीदं श्रीहरिः पुण्य नामाष्टोत्तरशतम् पठनाश्रवणान्मर्त्यः जीवन्मुक्तो भवेद्रिवा